तत्र ध्वनिः श्रूयते? इदानीं नास्ति, कुतश्चित् श्रूयमाणमस्ति। अस्तु इदानीं अस्तु एकनिमेषं। तर्हि मम स्यदः म्यूट् करोमि। अत्र भवन्तः स्क्रीन् शेरिङ्ग् यदस्ति तत् एनेबल् कुर्वन्ति चेत् अहं स्क्रीन् शेर् कर्तुं शक्नोमि। एवं करोमि, एकं निमेषम्। अधुना द्रष्टुं शक्नुवन्ति वा? शक्नोमि। ओ एवम् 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 आरभ्यता। अत्र पश्यामश्चेत् इतः प्राक् अस्माभिः नेचुरल् लैंग्वेज प्रोसेसिंग नाम किं भवति इति एतत् सर्वम् अस्माभिः किञ्चित् दृष्टम्। इतः प्राक् या कक्षा आसीत् अस्माकं तस्यां कक्षायां तावत् एतत् सर्वं दृष्टम्। अधुना तावत् तत् अन्तर्गतत्वेन अस्माभिः लैंग्वेज स्ट्रक्चर एवं एनालाइजर इति विषये किञ्चित् पश्यामः। ओके, टुडे वी आर गोइंग टू डिस्कस the language structure and the language analyzer. Before that, see, from a computational linguist as well as NLP researcher point of view, it is very crucial to understand the knowledge of how a language codes information and how much information it codes and where it codes. These are the three things required to understand a particular language. समाचारः नाम इन्फॉर्मेशन कुत्र वर्तते, कथं वर्तते, एवं कियान् नाम कियत् इन्फॉर्मेशन तत्र वर्तते इति एतत् सर्वम् अस्माभिः अवश्यं ज्ञातव्यम्। अवधेयाः अंशाः इमे वर्तन्ते। तस्य कः अभिप्रायः कः इत्युक्ते एकम् उदाहरणम् अहं वदामि। तत्र भवन्तः सर्वेपि जानन्ति इति मन्ये, there is a rule mentioned in Ashtadhyayi that is called समानकर्तृकयोः पूर्वकाले। समानकर्तृकयोः साउंड न्यूनमस्ति न श्रूयते। अधुना श्रूयते वा? अधुना श्रोतुं शक्नुवन्ति? श्रूयते। तत्र पश्यामश्चेत् तत् अष्टाध्याय्याम् एकं सूत्रं वर्तते, समानकर्तृकयोः पूर्वकाले इत्याख्यं सूत्रं वर्तते। श्रोतुं शक्नुवन्ति खलु? तत्र तस्य सूत्रस्य कः अर्थः इत्युक्ते पूर्वकालिकी या क्रिया वर्तते तत्र त्वा प्रत्ययः भवति यदि कर्ता एकश्चेत् इति खलु। समानः कर्ता भवति चेत् द्वयोः क्रिययोः तत्र पूर्वकालिकी या क्रिया वर्तते तत्र त्वा इति प्रत्ययः अस्माभिः योजनीयः इति। रामः ग्रामं गच्छति, रामः शालां गच्छति, पाठं पठति इति वर्तते। रामः शालां गच्छति, रामः पाठं पठति इति वाक्यद्वयं वर्तते। अधुना वाक्यद्वयस्य संयोजनं कर्तव्यम्। एवं तर्हि वाक्यद्वयस्य संयोजनं कर्तव्यं चेत् रामः शालां I request others to mute yourself. So रामः शालां गत्वा पाठं पठति इति वाक्यं निष्पद्यते। अधुना भवतां पुरस्तात् इदं वाक्यं वर्तते। So you have this sentence, रामः शालां गत्वा पाठं पठति. Having gone to the school,
Rama reads. Okay, so this is the meaning of this particular sentence. अत्र यदि पश्यन्ति चेत् अधुना एनालिसिस पॉइंट ऑफ व्यू पश्यामश्चेत् अत्र कथं वा अस्माभिः ज्ञातुं शक्यते एक कर्ता एक एव द्वयोः क्रिययोः इति। यतोहि तत्र कर्तृ नाम तत्र रामः पाठ नाम ग्रामं रामः शालां गच्छति इत्यत्र रामः वर्तते, रामः पाठं पठति इत्यत्र रामः वर्तते। यदा युगपत् अस्माभिः संयोजनं क्रियते, योजनं कुर्मः, तदा तावत् एकस्य कर्तृपदस्य तत्र लोपः वर्तते। न श्रूयते एकस्य कर्तृपदस्य लोपः वर्तते। अधुना श्रूयते वा? हेलो, श्रूयते श्रूयते मध्ये तत्र न्यूनम् अभवत् तदेव उच्यते। इदानीं श्रूयते। तदेव उच्यते। तत्र कथं वा एतत् सर्वम् अस्माभिः ज्ञातुं शक्यते? तत्र त्वा प्रत्ययः तत्र वर्तते, तर्हि त्वा प्रत्ययस्यापि कर्ता स एव इति कथं वा ज्ञातुं शक्यते? यतोहि एग्रीमेंट यदि पश्यामः, सम्बन्धः केन साकं वर्तते? कर्तृवाचकस्य पदस्य पठति इत्यनेन अस्माभिः उच्यते, एवं खलु सामान्यतया। किन्तु एतत् नाम गत्वा इत्यस्यापि कर्ता स एव इति अस्माभिः किञ्चित् चिन्तनीयमस्ति। तत् इन्फर्मेशन् तत्र त्वा प्रत्यये वर्तते, तत् अस्माभिः अवश्यं तत् सूत्रं सम्यक् अधीत्य अस्माभिः ज्ञातुं शक्यते। नाम पाणिनिः तथा इन्फर्मेशन् तत्र कोड् कृतवान्, तत्र निक्षिप्तवान्। इन्फर्मेशन् कुत्र वर्तते, कथम् अस्माभिः एतत् सर्वं कर्तव्यम्। अधुना लण् इति वर्तते, लण् इत्यत्र नकारः वर्तते माहेश्वरसूत्रेषु, एवम्। अनन्तरम् ऐवण् इत्यत्रापि नकारः वर्तते। तर्हि एकस्मिन् नकारे एकम् इन्फर्मेशन् वर्तते, अन्यस्मिन् नकारे अन्यद् इन्फर्मेशन् वर्तते। नाम कुत्र किम् इन्फर्मेशन्, तत्र कः समाचारः, कः आवश्यकः अंशः तत्र निक्षिप्तः इति अस्माभिः अवश्यम् अन्वेष्टव्यम्। एवमेव भाषायाम् अपि यत्किमपि वयं पश्यामश्चेत् तत्र अवश्यम् एतत् सर्वं भवत्येव। तद्विना किं भवति इत्युक्ते इट् इस् वेरी डिफिकल्ट फॉर द लिसनर टू डिकोड दैट पर्टिकुलर थिंग. First he should know where the information is coded and how much information is coded, and the main task of the listener is to retrieve that information that is coded in the language string. Here the string means the string can be a paragraph or clause or a sentence. String इत्यस्य अर्थः paragraph अपि भवितुमर्हति, पदमपि नाम वाक्यमपि भवितुमर्हति, एवं। तर्हि कुत्र कियत् इन्फर्मेशन् समाचारः निक्षिप्तः तत् कथम् अस्माभिः ज्ञातुं शक्यते, एतत् सर्वम् आदौ श्रोतॄणाम् एवं आदौ अवधेयः अंशः वर्तते। अनन्तरम् एतत् सर्वं यन्त्रमाध्यमेन कथं वा कर्तुं शक्यते इति ज्ञातव्यं। तत्र यन्त्रमाध्यमेन कर्तव्यं चेत् आदौ अस्माकं पार्श्वे किञ्चित् किं कर्तव्यं, कुतः इन्फर्मेशन् अस्माभिः स्वीकर्तव्यम् इति एतत् सर्वम् अवश्यं ज्ञातव्यमेव। तद्विना अस्माभिः किमपि कर्तुं न शक्यते। So that's why I have mentioned this particular thing. Yes. So today we are going to discuss the language structure. So what is the main purpose of this language structure? Why we have to study this, why we have to understand, and why we have to study this particular topic? The reason is the main goal of identifying the language structure is to establish the relation between information and the string it codes it. नाम वाक्यार्थस्य कः सम्बन्धः, नाम पदपदार्थयोः मध्ये कश्चन सम्बन्धः भवति खलु, सः सम्बन्धः कीदृशः, कथं वा अस्माभिः ज्ञातुं शक्यते, एतत् सर्वं स्ट्रक्चर् नाम निर्माणक्रमः भवति खलु। मया तावत् इतस्ततः किमपि वक्तुं न शक्यते। अस्माकं याः भाषाः वर्तन्ते तासु भाषासु एग्रीमेंट वर्तते, नाम पदानां क्रमः कश्चन वर्तते। तद् अस्माभिः इतस्ततः व्यत्यस्य अस्माभिः प्रयुज्यते चेत् तत्र किं भवति, ज्ञानं तावत् भवितुमर्हति, किन्तु तत् व्याकरणसम्मतं न भवति। अधुना एकम् उदाहरणं वदामि। आङ्ग्लभाषायां पश्यामः, भवन्तः सर्वेपि जानन्ति सब्जेक्ट् ऑब्जेक्ट् वर्ब् कन्स्ट्रक्शन् भवति इति, एवं।
cats kill rats इति एकं वाक्यमस्ति. Cats kill rats. भवन्तः सर्वेपि जानन्ति. नाम बिडालाः मूषकान् मारयन्ति एवम्, और बिडालाः मूषकान् घ्नन्ति इति एवं. किन्तु यदि व्यत्यस्य उच्यते चेत् नाम rats kill cats इत्युक्ते cats kill rats इत्यस्य यः अर्थः वर्तते किं स एव अर्थः अस्माभिः rats kill cats इत्यस्यापि अस्ति वक्तुं शक्यते. हेलो हेलो Position of the word determines the meaning. hello, someone is speaking. So hello. So just answering your question. Yes, madam. So the information is there in the position, right? So the information is there in the position. So cats kill rats is different from rats kill cats. So both are meaningful, but the meaning is different. Okay. So cats kill rats इत्यस्य नाम बिडालाः मूषकान् मारयन्ति. Rats kill cats इत्यस्य मूषकाः बिडालान् मारयन्ति. कदाचित् भवितुम् अर्हति. किन्तु संस्कृतभाषायां यदि पश्यामश्चेत् वयं तत्र इन्फर्मेशन् कुत्र वर्तते इन्फर्मेशन् इत्युक्ते विभक्तिषु वर्तते. एवं नाम बिडालाः मूषकान् मारयन्ति इति वाक्यं यद् वर्तते तत् इतस्ततः अहं प्रयुञ्जे चेदपि अर्थे कोऽपि भेदः नास्ति. नाम बिडालाः एव कर्तारः वर्तन्ते हननक्रियायाम्. एवं खलु, तत्र क्लेशः कोऽपि नास्ति. कुतः इत्युक्ते विभक्तिषु तादृशः समाचारः निक्षिप्तः वर्तते. विभक्तिं वयं दृष्ट्वा अनन्तरं तेन साकं सम्बन्धं नाम क्रियापदेन साकं सम्बन्धम् उपस्थापयामः, कर्तृत्वेन रूपेण वा कर्मत्वेन रूपेण वा. So there is a relation between the क्रियापद and the नामपद. क्रियाकारक भाव सम्बन्धः वर्तते, right? So we have to understand the relationship between the information which the string contains. नाम अधुना अस्मिन् वाक्ये स्ट्रिंग इत्युक्ते मूषकाः नाम बिडालाः मूषकान् मारयन्ति इत्यस्मिन् वाक्ये तद् इस् द स्ट्रिंग. तस्मिन् वाक्ये इन्फर्मेशन् कुत्र वर्तते इत्युक्ते पोजिशन् मध्ये नास्ति. अहं षोढ तद् वाक्यं प्रयोक्तुं शक्नोमि. एवं खलु, 3 factorial 3 into 2 into 1 नाम त्रीणि पदानि वर्तन्ते बिडालाः मूषकान् मारयन्ति इत्यत्र. षोढ विपरिणमय्य अहं वक्तुं शक्नोमि तत् सर्वमपि संगच्छते. मारयन्ति बिडालाः मूषकान्, मारयन्ति मूषकान् बिडालाः, बिडालाः मूषकान् मारयन्ति, बिडालाः मारयन्ति मूषकान्. एवं रूपेण षोडश अस्माभिः वक्तुं शक्यते. तानि सर्वाण्यपि वाक्यानि नाम अस्माभिः प्रयोक्तुं शक्यानि. तत्र नास्ति कापि विप्रतिपत्तिः. अतः अत्र अवधेय अंशः कः इत्युक्ते कुत्र सः समाचारः निक्षिप्तः. सर भवतां सौण्ड् तद् निष्कास्य पुनः स्थाप्यताम्. अत्र किमपि डिसोर्डर् अस्ति. एकवारं निष्कास्य पुनः. अधुना അനിൽ സാറേ, അത് സാറിന്റെ ഇവിടെ ഇല്ല, പൊതുവായിട്ടില്ല. സാറിന് ഉള്ളൊരു പ്രശ്നമാവും, നെറ്റ്വർക്കിന്റെ കംപ്ലൈന്റ് ആവാനാണ് സാധ്യത. അനിൽകുമാർ സാർ. Hello, am I audible to everyone? इदानीं समीचीनम् अभूत्. Yes. अस्तु अस्तु. So whatever I told, are you able to follow or again I have to explain? Yes, sir. This we can follow. Okay. Can follow. Great. So that's why we need to understand the language structure. So each and every string has some sort of information. Okay. That itself codes some information actually. So the purpose of the listener is to retrieve that information, and he has to establish the relation between the information with the string. Okay. So that is the main purpose of the language structure. Before going to this particular language structure, so I would like to explain a few components. So these components belongs to the linguistics. So we know that in linguistics there are some branches: phonetics,
phonology, morphology, syntax, semantics, and pragmatics. So these are the things. So when it comes to this language, नाम भाषा इत्युक्ते आदौ अस्माभिः एतत् सर्वं ज्ञातव्यम् एवं खलु तत् नाम पदानि दृष्ट्वा तत्र भीतिं माप्नुवन्तु अहम् एकैकं विवृणोमि फोनेटिक्स नाम किमस्ति इति वदामि इट इज द साइंटिफिक स्टडी ऑफ स्पीच साउंड्स नाम वर्णानां ध्वनिविशेषाः ये भवन्ति ध्वनिविशेषाणां नाम अर्थवतां ध्वनिविशेषाणां तत्र चर्चा भवति अस्मिन् विभागे फोनेटिक्स इति विभागे इट स्टडीज हाउ स्पीच साउंड्स आर आर्टिकुलेटेड ट्रांसमिटेड एंड रिसीव्ड नाम कथम अस्माभिः वर्णान् उपयुज्य नाम वर्णानां संक्रमणं कथं भवति कथं तेषां प्रचारः प्रसारः भवति इति एतत् सर्वम् अस्मिन् क्षेत्रे द्रष्टुं शक्यते फिजिक्स एतत् सर्वमपि अत्र भवितुम् अर्हति अनन्तरं फोनालजी भवति फोनालजी इत्यस्य कः अर्थः इत्युक्ते इट इज अ स्टडी ऑफ हाउ साउंड्स आर यूज्ड इन ए लैंग्वेज टू कन्वे मीनिंग तत्र सार्थकध्वनयः ये भवन्ति ते कथम् उपयोक्तुं शक्नुमः भाषावसरे इति एतस्मिन् विषये अस्मिन् क्षेत्रे महती चर्चा कृता क्रियमाणा च वर्तते अनन्तरं मॉर्फोलॉजी भवति मॉर्फोलॉजी इति गतपाठे मया उक्तं मॉर्फोलॉजी इत्युक्ते पदशास्त्रम् इति उच्यते पदशास्त्रं नाम पदम् अधिकृत्य अस्माभिः किमपि कार्यं क्रियते चेत् तत्सर्वम् अत्र भवितुमर्हति So the main purpose of the morphology is to deal with the internal structure of words in relation to the meanings. पदपदार्थयोः मध्ये सम्बन्धः कः इति अत्र वयं ज्ञातुं शक्नुमः। अनन्तरं सिंटैक्स इति भवति। सिंटैक्स इत्यस्य वाक्यनिर्माणक्रमः। अत्र अस्माकं याः भाषाः वर्तन्ते तासु भाषासु निर्माणक्रमः वर्तते नाम कथं प्रयोक्तव्यम् इति। संस्कृतभाषायां तावत् पदानि फ्री वर्ड ऑर्डर लैंग्वेज इति उच्यते अतः इतस्ततः भवन्तः प्रयोक्तुं शक्नुवन्ति किन्तु मलयाळ भाषायां वा द्रविडियन लैंग्वेजेस नाम तेलुगु तमिळ् कन्नड मलयाळम् अनन्तरं हिंदी भाषायां वा इतस्ततः पदानि व्यत्यस्य अस्माभिः प्रयोक्तुं न शक्यते कश्चन क्रमः वर्तते निर्धारितः क्रमः तद् अस्माभिः इतस्ततः क्रियते चेत् शाब्दबोधः भवितुं नार्हति अतः we have to stick to that particular syntax. Sir, एवं नास्ति मलयाळ भाषायामपि संस्कृतमिव एव नाम भेदः भवता तु किं inflectional language and positional language difference with that's what you are speaking no yes but see there is a syntax not inflectional and positional languages but syntax is there so you cannot for example in the case of this avyayas and particles you cannot interchange that article Rama and Sita are going if I say I cannot say and Rama Sita are going that sir, is impossible sir it's true in the case of English but not about Malayalam. How Malayalam is just can like you Sanskrit itself. okay in Sanskrit also cha Ramah Sita gachanti that is you cannot get the shabdapad actually you cannot get the valid cognition from that particular sentence okay so some in the case of some particles the order is fixed okay Arjunah eva dhanurdharah and Arjunah dhanurdhara eva so there is some sort of difference is there so that's what I am going to explain so that here comes the syntax so you have to stick to that particular thing or else you will get I mean meaning will be there but that is not the intended meaning in some cases okay yeah so the other thing is semantics in the case of semantics basically it's all about the study of meaning ardha viparinamah kadam bhavati ardha sanchayah kadam bhavati eta sarvam atra bhavantah drashtum shaknuvanti so there are 14 factors mentioned in the vakyapadiya sanyoga viprayoga and so on so I'm not going into those details whenever time permits me then we will discuss those things in a detailed manner and the pragmatics nama तत्र इदं पदं श्रुत्वा किम्बो एतत् नूतनं पदमिति भाति इति तत्र एकं वदामि पश्यन्तु बालकः क्रीडति सायाह्न समयः जातः तं दृष्ट्वा माता वदति अस्तङ्गतः सूर्यः इति तस्य कः अर्थः
अस्तङ्गतः सूर्यः इत्यस्य वाच्यार्थमिति पश्यामश्चेत् सूर्यः अस्तङ्गतः, द सन्सेट्, रैट्? ततोपि कश्चन अधिकः अर्थः प्रतीयते, सूर्यः अस्तङ्गतः, अधुना समयः अतीतः, अलं क्रीडय, इतः परं गृहम् आगच्छ इति खलु। तावत् दूरम् अस्माभिः चिन्तनीयमस्ति। माता किमर्थम् उक्तवती बालं दृष्ट्वा अस्तङ्गतः सूर्यः इति, तस्य कः अभिप्रायः? सो एतत् सर्वमपि प्राग्मेटिक्स् मध्ये अन्तर्भवति। नाम वर्ल्ड नॉलेज इज रिक्वायर्ड टू अंडरस्टैंड द मीनिंग दैट वाज uttered by the speaker. Okay, so these are the basic things we have to understand. And first, when it comes to this language, the basic structural building blocks of the language is called phonemes. Those are called varnas or aksharas. From aksharas we will form words. From words we will group the words, and those group, sometimes we will call it as sentence, sometimes we will call it as a phrase in English. Okay, so these are the things we need to understand. That's why I thought I should definitely discuss these things. Okay, anyway. Okay, so there are some structures mentioned in the book, whatever I referred to you people, that NLP from Paninian natural language perspective, that book is there, right? So in that book, you can see these structures, modifier, modified structure, and so on. Various structures are there. So first, if you take a group of words, नाम पदानां समूहः यदि स्वीक्रियते चेत्, कदाचित् अधुना चिन्तयन्तु पदद्वयं स्वीकृतं मया. I have taken two words. It's a group. So this group has some sort of information, right? कदाचित् information भवितुमर्हति खलु. कीदृशम् information इति वदामि अहम्. अधुना सुन्दरः रामः इति वदामि. सुन्दरः रामः. एतत् ग्रुप् इति वक्तुं शक्यते. नौन् ग्रुप्, एवं खलु. तर्हि अत्र information किमपि अस्ति वा? एतत् पदद्वयं दृष्ट्वा भवतां बुद्धौ किमपि आगच्छति? कश्चन सम्बन्धः भवतां बुद्धौ कदाचित् प्रतीयेत, एवं खलु. सः कः सम्बन्धः इत्युक्ते विशेषण विशेष्य भावात्मकः कश्चन भावाख्यः सम्बन्धः वर्तते, एवं खलु. तत्र विशेष्यवाचकं पदं रामः इति, विशेषणं तावत् सुन्दरः इति. एवं तस्य आङ्ग्लभाषायाम् एवम् उच्यते मॉडिफायर मॉडिफाइड स्ट्रक्चर इति. तत्र मॉडिफाइड इत्यस्य अर्थः विशेष्यम् इति उच्यते. एवम् उदाहरणार्थं मया अत्र दत्तम् आयरन् पंप इति. आयरन् पंप, एवं वाटर पंप. अत्र पंप इति विशेष्यं वर्तते, दट इज द हेड. विशेषं नाम तत्र अस्माभिः व्याकरणशास्त्रे उच्यते व्यापार मुख्य विशेषक शाब्दबोधः, अनन्तरं न्यायशास्त्रे उच्यते प्रथमान्तपद मुख्य विशेषक शाब्दबोधः, भावनाख्य शाब्दबोधः इति एवं मीमांसायाम् उच्यते खलु. तत्र मुख्य विशेषं किम् अस्ति इति. अत्र मुख्य विशेषम् इत्युक्ते हेड भवति, चीफ क्वालिफायर इति उच्यते आङ्ग्लभाषायाम्. अत्र हेड इति उच्यते, विशेष्यम् इत्यस्य हेड इति उच्यते. प्रकृते पंप इति यद् वर्तते तद् हेड वर्तते. तस्य मॉडिफायर किम् अस्ति इत्युक्ते विशेषणम् इति वक्तुं शक्यते. मॉडिफायर इत्यस्य तत् किम् अस्ति इत्युक्ते प्रकृते आयरन् अथवा वाटर. एवम् इदम् एकं स्ट्रक्चर वर्तते. आयरन् पंप इति वाक्यम् इति पदं दृष्ट्वा, इति ग्रुप ऑफ वर्ड्स, by looking at these words you can have some sort of relation. What is that relation? There is a modifier modifier relation between these two things based on the structure. So a pump that is made of iron, a pump that generates water, something like that. So the water pump. So words. And the other one is nominal adjective noun modification. So nominal is evam samanam both are same. No,
दृष्ट्वा नाम समूह तदेव रेड It shows the material. So here, example, it shows color. yes, show color. So विशेषणम भेदकम will eliminate the other, right? That's the meaning of the word visheshna. So that's why modification. Iron is not I mean, you cannot see any modification in the word iron pump and water pump. Yeah, but when it comes to Red Book and Short Girl, there is a obvious thing that you can see some sort of modification is happening because of the adjective, right? So that's why they have you know they have differentiated these two things. The first one is modifier structure, and the second one is nominal structure with adjective noun modification. नाम संस्कृतज्ञाः ये वर्तन्ते तेभ्यः एकवारं वदामि संस्कृतभाषायां विशेषणं नाम इतरव्यावर्तकम् एवं खलु भेदकं नाम विद्यमानेभ्यः अन्यान् व्यावर्तयति नाम नीलः घटः इत्यस्य घटाः बहवः सन्ति तेषु नीलं घटम् आनय इत्युक्ते नीलाख्य घटः अन्यान् व्यावर्तयति एवं खलु तदेव विशेषणस्य मुख्यं प्रयोजनं तत् अत्र द्वितीय भवन्तः वक्तुं शक्नुवन्ति एवं तृतीयं यदि पश्यामश्चेत् वर्बल स्ट्रक्चर विथ वर्ब नाउन मॉडिफिकेशन एवं अत्र एकवारं तत् प्रति गच्छामि अत्र पश्यामः so I am showing this from the Paninian perspective book okay towards NLP इति अस्ति खलु ततः दर्शयन् अस्मि are you able to see this thing yes sir okay so just 1 minute give me 1 minute yeah so here they have given these examples verbal structure with noun verb modification so in this category the verb is the head नाम क्रियावाचकम् एव क्रियापदम् एव विशेष्यं भवति नामपदं तावत् विशेषणं भवति इति उच्यते तत्र हा अत्र पश्यामश्चेत् क्रियापदं किमस्ति दौडा लडका दौडा बालकः धावति एवं तत्र लडका नाम बालकः इति अस्य विशेष्यं नाम क्रियापदं तत्र विशेषणं किं भवति इत्युक्ते बालकः तत्र प्रकारः भवति कर्तृत्वेन अन्वयति एतत् सर्वम् अस्य क्रियाकारकभावसम्बन्धः इति वक्तुं शक्यते अग्रे एवम् अनन्तरं द्वितीयम् एग्जाम्पल् एतैः दत्तं लड़के ने पानी पिया इति लड़के ने पानी पिया इत्यत्र नाम बालकः जलम् अपिबत् एवं तत्र अत्र भवन्तः द्रष्टुं शक्नुवन्ति सम्यक् कः जलं पीतवान् इत्युक्ते बालकः किं पीतवान् इत्युक्ते जलं पीतवान् अत्र किञ्चित् मॉडिफिकेशन् द्रष्टुं शक्नुवन्ति भवन्तः अन्यः कश्चन पीतवान् कश्चन रामः वा चैत्र वा मैत्र वा कश्चन पीतवान् किं पीतवान् दुग्धं वा अनन्तरं दधि वा तत्सर्वं न तक्रं वा जलमेव पीतवान् तर्हि अत्र भवतां तत्र मॉडिफिकेशन् किञ्चित् द्रष्टुं शक्नुवन्ति किन्तु पूर्वतनवाक्ये तत्र एक्टिविटी इट एक्सप्लेन्स द एक्टिविटी नाम स्थितिं वयं ज्ञातुं बालकः स्वपिति इत्यत्र तत्र शयनावस्था अस्माभिः उच्यते एवं अतः वर्बल स्ट्रक्चर विथ नाउन वर्ब मॉडिफिकेशन इत्युक्ते
अत्र भवन्तः एवं द्रष्टुं शक्नुवन्ति यत् क्रियाकारकभात्र ईदृशः निर्माणक्रमः अस्माभिः उपयोक्तुं शक्यते इति। तावता अत्र विरमामि, अन्यत् प्रति न गच्छामि। इतोपि कश्चन विचारः अन्तः वर्तते, तत् अहं न पाठयामि अधुना। अनन्तरं verbal structure with verb as an agreement of head verb. अत्र पुनः अत्र गच्छामः। हाँ, so हाँ, verbal structure with verb as argument of the head verb. अत्र उदाहरणम् आङ्ग्लभाषायां पश्यामः। The boy said that he flew a kite. हिंदी भाषायाम् उच्यते लड़के ने कहा कि उसने पतंग उड़ाई. So here you can see who is the karta of the saying activity. That activity is there, na? Ladka. नाम बालकः अवदत् यत् किं मम पतंगः वा, लड़के ने कहा कि उसने पतंग उड़ाई. हाँ, उड़ाई, उसने पतंग उड़ाई. हाँ, मया पतंगस्य उड्डयनं कृतं वा किमपि वक्तुं शक्यते. तर्हि अत्र पश्यामः, लड़का कर्ता भवति, बॉय इज द कर्ता of the activity to say, and this entire thing, usne patang udai, this entire thing will be the karma of that saying activity. So one verb is an argument for the entire, for the other verb. So here the head verb is kaha, and this entire argument is there, na, usne patang udai. This will become the karma of the कहा. सो संस्कृत भाषायामपि वयं एवं वक्तुं शक्नुमः. सः एवम् अवदत् यत् तस्य पुस्तकं कलाशालायां त्यक्तम् इति किमपि. तत्र एकं नाम द्वितीयं वाक्यं यत् भवति तत् सम्पूर्णं वाक्यं पूर्वस्य वाक्यस्य यत् क्रियापदं वर्तते अवदत् इति तस्य वाक्यकर्म भवति. So that entire thing will be the karma of the previous main verb, that is the chief qualificant. So that's why here they are saying that verbal structure with verb as argument of the head verb. Atra pashyantu. So this entire structure is there, usne kaha. So he flew a kite. That entire thing will become the karma of the previous verb, that is called said. So say is the activity. So this is the another structure, verbal structure with verb as a argument of the head verb. And the other thing is nominal structure with participle verb as a modifier of a noun. एतत् सामान्यतया पश्यामश्चेत् शत्रन्तप्रयोगाः यदि भवन्ति चेत् तत् अत्र अस्माभिः द्रष्टुं शक्यते. धावन्तं बालकं पश्य. एवं तत्र धावन्तं बालकं पश्य इत्यत्र धावन् बालकः एवं तत्र बालकः यद् वर्तते, बालकः इति पदं यद् वर्तते तत् नौन् नामपदं वर्तते. तस्य विशेषणं किम् अस्ति इत्युक्ते धावन् इति. एवं खलु? तादृशाः प्रयोगाः अत्र भवितुम् अर्हन्ति. अतः ते पुनः एतत् एकं कैटेगरी रूपेण स्थापितवन्तः. तत्र मुख्य विशेषं किम् अस्ति इत्युक्ते नामपदमेव भवति, किन्तु तत्र विशेषणं किम् अस्ति इत्युक्ते तत्र पार्टिसिपल इत्युक्ते तप् प्रत्ययः, अनन्तरं शत्रु प्रत्ययः, शानच् प्रत्ययः, एते सर्वेपि पार्टिसिपल इति व्यवहारः भवति. प्रेजेंट अनन्तरं पास्ट इति एतत् सर्वं वयं वक्तुं शक्नुमः. एतत् अनन्तरं अत्र पश्यन्तु, लड़का इज द कर्ता ऑफ द भाग. नाम धावनक्रियायाः कर्ता कः? बालकः.
अनन्तरं verbal structure with verb modification इति वर्तते. Verbal structure with verb modification. अत्र इतः प्राक् मया उक्तं रामः ग्रामं शालां गत्वा पाठं पठति इति. तत्र गत्वा इत्यस्य पठति इति पठनक्रियया साकं सम्बन्धः वर्तते. So that verb मुख्य क्रिया is the chief qualificant. मुख्य विशेष्यं किमस्ति इत्युक्ते पठनक्रिया. तत्र इदं तावत् किमस्ति इत्युक्ते गत्वा इति मॉडिफायर भवति. एवं तत्र अत्र पश्यन्तु, लड़का आम खाकर घर गया नाम बालकः आम्रफलं भुक्त्वा गृहम् अगच्छत्. बालकः आम्रफलं भुक्त्वा गृहम् अगच्छत्. Having eaten the mango, the boy went home. अत्र भुक्त्वा इति यद् वर्तते तत् केन साकं सम्बद्धं भवति इत्युक्ते मुख्यक्रियया नाम गमनक्रियया साकम्. अगच्छत् तत्र गमनक्रिया वर्तते, तेन साकं तत् गत्वा इति त्वान्त यद् वर्तते त्वान्तं पदं तत् सम्बद्धं भवति. तस्य वर्बल स्ट्रक्चर विथ वर्ब मॉडिफिकेशन इति उच्यते. तत्र एवं स्ट्रक्चर भवति चेत् सम्बन्धः कथं भवति इत्युक्ते क्रियापदेन साकं सम्बन्धः भवति. अत्र रामः भुक्त्वा पीत्वा स्नात्वा ग्रामं गच्छति इति वाक्यम् अस्ति चेदपि तत्र भुक्त्वा पीत्वा इत्यत्र परस्परं सम्बन्धः न भवति. भुक्त्वा गच्छति, पीत्वा गच्छति, स्नात्वा गच्छति इत्येव अर्थः भवति. यतोहि तत्र मीमांसायाम् एकं वर्तते गुणानां च परार्थत्वात् इति. So you should not relate these subordinatory things with each other. You have to relate these with the main verb. So that is the concept here they have explained by this particular heading, verbal structure with verb modification. So you have to understand these things, how the information is coded. So how a listener is getting the idea, how he is decoding, how that particular sentence has coded that information, and how to retrieve that information for our processing. Without that information you cannot process. So you should have some sort of knowledge that okay, this is the particular thing, this is related to that kriya pada by this particular relation. So first we should understand how language works and how we can mark the relations. Then we can easily process these particular things to the machine. By writing some programs so that the machine will be in a position to generate the analysis without having any ambiguities. नाम संशय रहिततया अस्माभिः यत्किमपि अपेक्षितं चेत् आदौ भाषाज्ञानम् अपेक्षितं. तत्र इन्फर्मेशन् कुत्र वर्तते, कथं वर्तते इति एतत् सर्वं ज्ञातव्यं. तद् ज्ञात्वा अस्माभिः यत्किमपि प्रोग्राम लिख्यते चेत् यन्त्रमाध्यमेन तत् यन्त्रं तावत् तत् सर्वं प्रोसेस् कृत्वा अस्मभ्यम् अभीष्टम् औट्पुट् ददाति. सो तदेव एतस्य सर्वस्यापि मुख्यम् उद्देश्यम्. अनन्तरं अत्र पश्यन्तु, नॉमिनल स्ट्रक्चर विथ वर्बल नाउन्स इति एकं वर्तते. तस्य अत्र पश्यन्तु, अत्र क्तान्त इतः प्राक् अस्माभिः शत्रन्त प्रयोगस्य विषये अस्माभिः दृष्टम्. अत्र क्तान्त प्रयोगस्य विषये उच्यते. अत्र गतः इति वर्तते खलु. गतः इति यद्यपि तत्र क्रियांशः वर्तते नाम धात्वंशः वर्तते, अथापि अस्माभिः तत्र नामपदम् इत्येव अस्माभिः स्वीक्रियते खलु. तो प्रातिपदिकसंज्ञा भवति, अनन्तरम् अस्माभिः एतत् सर्वं किमपि कार्यं भवति तत् सर्वं कर्तुं शक्यते. So even though that gataha, kritaha and all other things are there, they do have the expectancy, verbal expectancy, right? Ramaha shalam gataha. So Rama is the karta of the gataha. So here the kta pratyaya is in kartari, and Ramena shala gata. Then you can say here the kta pratyaya is in karmani.
So here the pratyaya has some sort of inflections. नाम तस्य अस्माभिः प्रयोगाः एवं भवतुं गतः गतौ गताः गतं गतौ गतान्, these are called inflections. किन्तु तस्य आकांक्षा वर्तते अन्येन पदेन साकं, कः गतः, कथं सः अनेन अस्माभिः सम्बद्धं शक्यते, नाम कर्तृत्वेन वा कर्मत्वेन, एतत् सर्वम् अस्माभिः द्रष्टुं शक्यते. अनन्तरं गतः इत्यस्यापि काचित् आकांक्षा वर्तते, अनन्तरं क्रियापदेन कः सम्बन्धः वर्तते इति अस्माभिः अग्रे निरूपयितुं शक्यते. सो दट् इस् काल्ड्, ओ सारी, तद्विषये अत्र उच्यते. Sorry. Nominal structure with verbal nouns. A verbal noun behaves like a noun, but it maintains many of its properties as a verb. मया उक्तं खलु, तत्र आकांक्षा या वर्तते ता शान्ता न भवति. So there is a mutual expectancy, even though you can say it is a noun. Gatah, kritah, the tantas are nouns only, but they do have some sort of expectancy. So if that is the case, then how can you mark the relation? For that they have shown this picture. So the sentence is राम का घर जाना, राम का घर जाना मोहन को अच्छा लगा. So राम को घर जाना मोहन को अच्छा लगा. रामः कर्ता वर्तते गमनक्रियायाः, अनन्तरं गृहं कर्म वर्तते, अनन्तरम् एतत् सम्पूर्णं वाक्यं कर्म वर्तते, तस्य अच्छा लगा इत्यस्य, अनन्तरं मोहनः कर्ता वर्तते अच्छा लगा इत्यस्य. एवं अस्तु. अधुना एके संशयाः सन्ति चेत् प्रष्टुम् अर्हन्ति भवन्तः. एतावत्पर्यन्तम् अत्र संशयाः सन्ति चेत् एकवारं पृच्छन्तु, अनन्तरम् अग्रे गच्छामः. संशयाः सन्ति वा? Am I audible, by the way? Yes, sir. You are audible. Not audible? Sir. Yes. Audible. Yes. Sir. तत्र विविधा भाषा सन्ति इत्यत्र तत्र विविधासु भाषासु विविधरीत्या तत्र सेंटेंस स्ट्रक्चर भवति. उदाहरणतया राम ने रोटी खाई. रोटी तो स्त्रीलिंग है, इसलिए एक कर्म का लिंग वचन के अनुसार भूतकाल में नए प्रत्यय का प्रयोग एवं कर्म का लिंग वचन अनुसार उसका प्रयोग करना है हिंदी में. सही में. परंतु संस्कृत में ऐसा नहीं है, इंग्लिश में ऐसा नहीं है. न केवलं तत्, यू हैव मेंशन्ड द रिपोर्टेड स्पीच. He said, Lata said that something is given here. But see, yes sir, I understood your point. Yes. In that sentence, whenever we use the simple present tense in the sentence, we have to change in the report speech as simple past tense. If it is past tense used, then we have to change reported speech as the past perfect. For example, he said Leda went to school. He said that Leda had gone to school. It is the method of the English. Such a method is not used in Sanskrit. Yes. That's why we cannot compare these sentences for examples. No. I understood your point, but I am not comparing that sentence with the Sanskrit actually. So I thought that there is some sort of relation marking. So here relation between the subject and the main verb. Yes. So here the entire sentence will be the other sentence. So the subordinate clause will be the karma. A principal clause is there and a subordinate clause is there. Yes. Okay. So that's what I said. So the subordinate
clause will be the what karma for the principal clause. That's what I said of the kriya pada actually in the principal clause. Okay, okay, So okay. that's my intention, sir. Okay, sir. Okay, sir. Any other doubts? Yeah, thanks, sir. Good question. Yeah. Welcome. Yeah. So any other queries? So if you have any doubts, you can ask me. So maybe because of the time constraints, maybe I think we can discuss the other thing, language analyzer, on day after tomorrow. So meanwhile, what you people can do is, I think Udayji might have shared this book, Pani Perspectives. So just go through the things, whatever so far we have discussed. And if you have any doubts, we can discuss those things in the upcoming session. Okay? Is this fine? Okay, sir. Okay, Yeah, okay, thank you, fine, sir. sir. Thank you. Fine. So Thank you very because much. yeah, I have another meeting also at 8:30, so I have to, because of some other network technical glitch was there, I can understand. But I think from next session onwards, we should be very careful. Yeah, And we will be very careful. Sorry for the yeah, no, disturbance. no, not at all. I can understand. So or else we could have discussed so many things. So that's why. So yeah, I don't have any problem at all. But yes, so maybe I request all the participants, if you can join for the next session by 6:45, so that we can reduce this type of problems and all other things. We can resolve these things. If you have any problem in the 15 minutes spam, you can discuss all those things and we can resolve. Okay? And it will be very difficult for the host to every time attend the call, and he has or she has to do so many things, and they are not in a position to listen those concepts. So we should not trouble the host and others. So this is my humble request. Anyway, thank you. Dhanyavadaha. So if you have any doubts, you can ask me in the group also, or else you can write to me in person and mail also. Okay? One request, please open your video and audio. Now we have a icebreaking session. We will have an icebreaking session. Sir, Acharyah अत्र भविष्यति वा? कस्मिन् विषये? सार्ध-अष्टवादनपर्यन्तं स्यात्. ओहो, कस्मिन् विषये इदं? नास्ति, अत्र अस्माकं परिचयः, अत्र बहवः सन्ति, तत्र परिचिताः न सन्ति किल, तदर्थं परिचयार्थम् अत्र सर्वे स्वकीयं परिचयं कुर्युः अत्र, तावदेव. ओहो, एवं वा? अस्तु, आचार्यस्य आदौ अहं मम परिचयं ददामि. अस्तु. नमस्कारः, सर्वेभ्यः नमो नमः. अहं पवनकुमारः. अहम् अत्र चिन्मय विश्वविद्यापीठे सहायकाचार्यपदे अस्मि. तत्र भाषा एवं साहित्याध्ययन विभागः वर्तते. स्कूल ऑफ लिंग्विस्टिक्स एंड लिटरेरी स्टडीज इति विभागः वर्तते. तत्र सहायकाचार्यपदे अस्मि. तत्र अहं व्याकरणम् एवं विशिष्य व्याकरणं मम प्रथमं शास्त्रमस्ति. अनन्तरं स्पेशलैजेशन् तत्रैव अस्ति. तदनन्तरं लिंग्विस्टिक्स पाठयामि. अनन्तरं NLP अधुना किञ्चित् आरब्धमस्ति, इदं प्राथम्येनैव इदं प्रथमतया तत्र आरब्धमस्ति. इतोपि तत् अग्रे गन्तव्यमस्ति. अनन्तरं शोधकार्यमपि कुर्वन्नस्मि. नाम शोधकार्यं नाम शोधपत्राणि तत्सर्वं परियोजनाः वर्तन्ते, तत्सर्वं क्रियमाणमस्ति. अनन्तरं हैदराबाद् विश्वविद्यालयतः मम शोधकार्यम् अभवत्. एवं मम संक्षेपः परिचयः वर्तते. एवं, धन्यवादाः. सातुलुरी अस्ति, सातुलुरी नाम किं भवति? सातुलूरी इति गृहनाम भवति. नाम अस्माकम् एकं तत्र स्थलं वर्तते आन्ध्रदेशे. तत्र सातुलूरी इत्याख्यः कश्चन प्रदेशः वर्तते. तस्मात् वयं सर्वेपि आगताः इति अतः तद् नाम सूचयितुमेवमस्ति. अहम् आन्ध्रदेशे एव आपणं तिरुपतौ. एवम्, अहमपि तत्रैव अधीत्य एव आगतवान्. इतः परम् अजयकुमार महोदयः स्वकीयं परिचयं कुर्युः. अजयकुमार महोदयः सन्ति किल? अजयकुमार सर्, नमस्ते.
मम अजयकुमार त्रिपुणितर संस्कृतमहाविद्यालये वेदान्तविभाग अध्यापकः प्रायेण सर्वेपि देशीयाः इति परिचिताः इति मन्ये एवं तिरुवनन्तपुरं देशीयाः अपि केचन न ये अत्र सन्ति ते सर्वे मम परिचिताः अपि अन्येषां परिचयः भवतु इदानीं इतरराज्येभ्यः जनाः सन्ति तेषामपि परिचयः भवति इति मन्ये तदेव उत्तमम् इति मन्ये समाप्तम् इतः परं अनिलकुमार महोदयः मम नाम उदय महोदयेनैव उक्तम् अनिलकुमार इति मम नाम तिरुपतौ एवं काञ्ची अधीतवान् अत्र इदानीं संस्कृत कलाशालायाम् अध्यापकत्वेन कार्यं करोमि अहं तु व्याकरणम् एवं साहित्यमपि अधीतवान् इति मन्ये एवं साहित्यविभागे मुखं न सम्यक् पश्यामि अत्र किमपि फाल्ट् अस्ति किमिति न जाने नेट् फाल्ट् अस्ति किमिति न जाने अस्तु इदानीं सम्यक् अस्ति अजिमोन् महाशयः अजिमोन् सर् अजिमोन् नास्ति अस्तु अस्तु उच्यतां श्रूयते अजिमोन् अत्र त्रिपुणितर संस्कृतमहाविद्यालये न्यायविभागे अध्यापकः अस्मि अत्रैव पठितवान् नमस्कारः कुत्रैव पठितवान् अत्रैव त्रिपुणितर संस्कृतमहाविद्यालये एव पठितवान् अस्तु इतः परम् अनुषा अनुषा अस्ति वा अनुषा अस्ति वा नास्ति इति मन्ये तर्हि अनिलकुमार वेण्मणि अनिल सर् नास्ति अत्र एकं कार्यमस्ति उदयमाश् अत्र केषाञ्चित् कनेक्षन् कट् अभवत् इति केचन वदन्ति तत् समस्या इदानीं केषामपि 30 जनाः एव इदानीं तिष्ठा റീജോയിൻ ചെയ്യാൻ പറഞ്ഞാൽ മതി अस्तु टीचर् एव उक्तवती सा इदानीं प्रत्यागतवती कक्षा वस्तुतः गता अशोक कुमार सर त्रिपुणितर संस्कृत महाविद्यालये न्यायविभागे अध्यापकः भवति अनन्तरं गौरी मैडम गौरी श्रूयते श्रूयते नास्ति जिजि कोऽपि अन्धः आगन्तुं न शक्तवन्तः इदानीं शिहाब् महोदयः आगतवन्तः गौरी महोदय इदानीं गौरी इदानीम् आगता अस्ति सा स्वकीयं परिचयम् इदानीं कुर्यात् तदभ्यन्तरे गिरीश् एम्पि अस्ति वा गिरीश् तिरुवनन्तपुरं संस्कृतमहाविद्यालयात् गिरीश् नास्ति इति मन्ये गिरिजा मैडम गिरिजा टीचर अहं गिरिजा त्रिपुणितरायां कार्यं करोमि व्याकरणविभागे अस्तु न एच्ओडि किल तद् सर्वमपि वदतु वाक्यद्वयेन मास्तु वाक्यत्रयेण वा वाक्यचतुष्टयेन वा वक्तुं शक्यते चिन्ता नास्ति अस्तु इतः परं ग्रन्थि अस्तु ग्रन्थि इतः परं ग्रन्थि अस्ति वा आम् अस्मि महोदय अस्तु नमस्कारः नमो नमः श्रूयते युष्मा भवत्याः सौण्ड्
ध्वनिः ब्रेक् भवति ध्वनेः आचार्य आं ध्वनिः न श्रूयते नमस्कारः आमाम् श्रूयते